कृष्णाजिनमवधूनोति कृष्णाजिनमिति कृष्णाजिनम् अवधूनाति धूनात्यवावधूनाति महिमे धूनात्यवावधूनाति मे धूनाति महिमे धूनाति धूनाति महे महिमे मे धूनाति धूनाति महे अस्मै लोकास्मास्मै लोकाः प्रीताः लोकाः प्रीताः प्रीता लोकाः भवन्तीति भवन्ति युष्मन्तम् वर्चस्वन्तम् अथो अधिपतिम् विशाम् अस्याः पृथिव्याध्यक्षम् इममिन्द्रवृषभम् कुरु One second. Mira. Un segundo. ఆధ్యాత్మిక సాంస్కృతిక ఛానల్ హెచ్డి టీవీ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. మీ హెచ్డి టీవీ.